ओम युगं वस्त्राणि वसावसाथे इवो नक्षत्राणं तमो असर्गाः अवादितमदतानि विश्वा ऋतेन मित्रा वरुणा सजेते वरुणाक्षीरमात्मनः वासागुं सिमभगावश्च अन्नपानेक सर्वदा ततो मे श्रियमावः यज्ञेश्वराय वस्त्रं समर्पयामि। ॐ यो दीक्षामतिवेदयति सप्ताहं प्रचलन्ति सप्तमैषे विसञ्जाः प्राणादीक्षा प्राणैरेव प्राणादीक्षामवरुन्धे पूर्णाहुतिमुत्तमां ज्योति सर्वं वै सर्वमेवाप्नोति अतो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति याः बलिनीर्याः पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मञ्जन्मकुंहसः मूर्धानं दिवोऽहं पृथिव्यामईश्वरमृताय जातमग्निम् अग्निं सम्राजमतिथिं ओषधयः संवदन्ते सोमेन सहराज्ञा यस्मै करोति ब्राह्मणस्य पुत्राजं पारयामसि स्वाहा ओषधिभ्यं नमः। सरस्वतीमा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम् मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे पस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मर्दञ्च मे मृतञ्च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे देवेभ्यो गातुभ्यो यज्ञान परमात्मनिदं नमः। सोद्धारान्यो देवता होमान्ते पूर्णाहुतिर्मुहूर्तः सुमुहूर्तोऽस्तीत्यनुगृह्णन्तो